राधिकृष्ण ॐ गुरुभ्यो नमः श्रीमन्नारायणीयं दशकं फो अष्टाङ्गयोगं कल्यता मम कुरुष्वतावतीं कल्यते पासनं यया स्पष्टमष्टविदयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयां आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्गजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य प्राणवायुमपि यम्य निर्मलाः इन्द्रियाणि आस्महे भवतु अस्फुटे वपुषिते प्रयत्नतः धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्तररात्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ज्ञानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी उन्मिषन्मधुरता हृदात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देवभासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेमशुक नारदादिवत् त्वत्समाधिविजये तु यः पुनः मक्षुमोक्षरसिकः क्रमेण वा योगवश्यमणिलं षडाश्रयैः उन्नयत्यज सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्ततः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षकैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्तितोत्तमहरालये यथा शेषवक्त्रदघनो ईयते भवतु पाश्रयस्तदा वेदशः पदमतः पुरैव वा तत्र वा तव पदे वसन् प्राकृतप्रलययेति मुक्तता स्वेच्छया खलु पुराभिमुच्यते संविभित्य जगदण्डमोजसा तस्य च महो महोनिलत् यो मगत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशं सुखी याति ते पदमनावृतं दिभो अर्चिरादिगदिमीदृशी व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मकभवद्गुणोदयान् उच्चरन्तमणिलेश पाहि मां श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द राधेकृष्ण